परोक्षं प्रत्यक्षमन्यत् मतिः स्मृतिः संज्ञा चिंता विनि बोध इत्यनर्थान्तरम्। तदिन्द्रियानिन्द्रिय निमित्तम अवग्रहे हवाय धारणः बहु बहुविध क्षिप्राणि श्रितानुग्ध्रुवाणां सेतराणाम्। अर्थस्य व्यञ्जनस्यावग्रह न चक्षुरनिन्द्रियाभ्यां श्रुतं मति पूर्वं द्वनेकद्वादश भेदं भव प्रत्ययो वधिर्देव नारकाणां क्षयोपशम निमित्तः षट्विकल्पः शेषाणां ऋजु विपुलवती मनः पर्ययः विशुद्ध प्रतिपाताभ्यां तद्विशेषः विशुद्धि क्षेत्र स्वामी विषयेभ्यो वधि मनः पर्ययोः मतिश्रुत्योर निबंधो द्रवेश वसर पर्यायेषु रूपिष्ववधेः तदनंत भागे मनः पर्यस सर्वद्रव पर्यायेषु केवलस्य एकादीनि भाज्यानि युगपदे कस्मिन्ना चतुर्भ्यः मतिसुतावध्यो विपर्यस्य सादस्तो रविशेषाद यदृच्छोपलब्धे ऋणमत्वत् नैगम संग्रह व्यवहार रज्जु सूत्र शब्द संभिरूढ़ भूतान्यः इति तत्वार्थ सूत्रे मोक्ष शास्त्रे प्रथमोऽध्याय। नमो नमः। औपशमिक क्षयिकौ भावौ मिश्रस्य जीवस्य सतत्व मौदयिक परिणामिकौ च द्विनवाष्टादशैकविंशति त्रिभेदा यथाक्रमं सम्यक् चारित्रे ज्ञान दर्शन दान लाभ भोगोपभोग वीर्याणि च ज्ञानाज्ञान दर्शन लब्धेयश्च चतुस्त्रि पंचभेदा सम्यक् चारित्रे संयमा संयमाश्च गति कषाय लिंग मिथ्या दर्शना ज्ञाना संयता सिद्ध लेश्याश्च चतुश्चतुस्त्रये कै कै कैक षड् भेदा जीव भव्या भव्यत्वानि च उपयोगो लक्षणं स द्विविधोष्ट चतुर्भेदः संसारिणो मुक्ताश्च समनस्का मनस्कः संसारिणस्य त्रस्थावराः पृथिव्यप्तेजो वायुवनस्पतयः स्थावराः द्विनेन्द्रियदयस्त्रसाः पंचेन्द्रियाणि द्विविधानि निर्वित्युपकरणे द्वैन्द्रियां लब्ध्युपयोगौ भावेन्द्रियं स्पर्शन रसन घ्राण चक्षु श्रोत्राणि स्पर्श रस गंध वर्ण शब्दास तदर्था श्रुतमनीन्द्रियस्य वनस्पत्यन्तानामेकं कृमिपिपीलिका भ्रमर मनुष्यादिना में कैक वृद्धानि संगिनः समनस्का विग्रहगतौ कर्म योगः अनुश्रेणी गतिः अविग्रह जीवस्य विग्रहवती च संसारिणः प्राक् चतुर्भ्यः एक समय विग्रह एकं द्वौ त्रीन् वानाहारकः सम्मूर्छन् गर्भोपपादः जन्म सचित शीत संवृत्ता सेत्रा मिश्राश चैकशश तद्योनयः जरायुजाण्डज पोतानां गर्भः देवनारकाणामुपपादः शेषाणां सम्मूर्छनम् औदारिक वैक्रिय काहारक तेजस कर्मराणि शरीराणि परम सूक्ष्मं प्रदेशतो संख्येय गुणं प्राक् तैजसात् अनंत गुणे परे अप्रतिघाते अनादि संबंधे च सर्वस्य तदादिनी भाज्यानि युगपदे कस्य चतुरभ्य निरुपभोग मनन्त्यम गर्भ सम्मूर्छनज माध्यम औपपादिकं वैक्रियकं लब्धि प्रत्यम च तेजसमपि शुभं विशुद्धिमव्याघाति चाहारकं प्रमत संयतस्यैव नारक सम्मूर्छिनो नपुंसकानि न देवः शेषाश त्रिवेदा औपपादिक चर्मोत्तम देहा संख्यै वर्षायुषो न पवर्त्यायुषः इति तत्वार्थ सूत्रे द्वितीयो अध्याय। नमो नमः। पढ़ो, तृतीय अध्याय शुरू करो। रत्न शर्करा बालुका पंक धूम तमो महातमा प्रभा भूमयो घनाम्बु बाताकाश प्रतिष्ठा सप्ता दोधा तासु 30 पंचविंशति 15 त्रिपंचोनैक नरक सत सहस्राणि पंच चैव यथाक्रमं नारका नित्या सुप्त लेस्या परिणाम देह वेदना विक्रिया। परस्परोदिरित दुःखा संक्लिष्टा सुरोदिरित दुःखाश्च प्राक् चतुर्थ्या तेष्वेक 317 17 22 33 सागरोपमा सत्वानां परा स्थिति जम्बूदीप लवणोदादया सुम्नामानो दीप समुद्रा द्विर्द्विर्विस्कंभा पूर्व पूर्व परिक्षेपिणो बलयाकृत्या तन्मध्ये मेरु नाभिवृत्तो योजन सत्सहस्र विस्कंभो जम्बूदीपा भरत हेमवत हरिविदे रम्यक हिरण्यवतैरावत वर्षा क्षेत्राणि तद्विभ्याजिना पूर्वापरायता हिमवन महाहिमवन निषद नील रुक्किम शिखिणो वर्षधर पर्वता हिमार्जुन तपनी वैडूर्य रजत हिममया मणि विचित्र पार्श्वा उपरी मूले च तुल्य विस्तारा पद्म महापद्म तिंगिच केसरी महापुंडरिक पुंडरिका हृदयात्तेषामुपरि प्रथमो योजन सहस्रायां तदर्ध विस्कंभो हृदया 10 योजनाभागः तन्मध्ये योजनं पुष्करं तत् द्विगुण द्विगुणा हृदया पुष्करणी च तन्निवासिनो देव्या श्री ह्रीं कृति कीर्ति बुद्धि लक्ष्म्या पल्योपमा स्थित्या सा समानिक परिसत्का गंगा सिंधु रोहित रोहितास्या हरि धरिकांता सीता सीतोदा नारी नरकांता सुवर्ण रूप कुला रक्ता रक्तोदा सरितस्तन मध्यगा द्रयो द्रयो पूर्व पूर्वांगा पूर्वः पूर्वगः पूर्वा शेषा त्वापर्गा 14 नदी सहस्र परिवृत्ता गंगा सिंध बादयो नद्या भरता 26 पंचयोजन सत विस्तारा षट् चौकेन 20 भागा योजनस्य तत् द्विगुण द्विगुण विस्तारा वर्षधर वर्षा विदेहांता उत्तरा दक्षिण तुल्या भरत ऐरावतयो वृद्धि रासो षट् समाभ्याम मुत्सर्पणी यपसर्पणीभ्याम तभ्यामपरा भूमयो वस्थिता 1 2 3 पल्योपम स्थित्यो हेमवतक हरि वर्षक देव कुर्वका तथोन्तरा विदेहेषु संख्ये काला भरतस्य विस्कम्भो जम्बूदीपस्य 90 सद्भागा द्विर्घातकी खंडे पुष्करार्धे च प्राक् मनुसूत्रान् मनुष्या मानुषसूत्र। आर्य लेच्छाश्च भरतैरावत विदेहा कर्म भूमयो नत्र देव कुरुंतर कुरुभ्या निरस्थिति परावले तिरुपल्यो मानंतर मुहूर्ते तिर्यक्ष मुहूर्ते योजिनां च इति तत्त्वासु तृतीय अध्याय। नमो नमः। उदक चंदन तंदुल पुष्प कई चर सुदीप सुधूप फलार्घि कई धवल मंगल गान रवा कुले जिन ग्रहे जिन सूत्र महाम यजे। ओम ह्रीं तत्वार्थ मोक्षशास्त्रे तृतीय अध्याय नमः। जलादि अर्घम नृपामिति। बहुत अच्छा। चतुर्निकाया आदितस्त्रिषु पीतान्तलेश्या दशाष्ट पंच द्वादश विकल्पः कल्पोत्पन्न पर्यन्ता इंद्र सामानिक त्रयस्त्रिंश पारिषदात्म रक्ष लोकपालानिक प्रकीर्ण काभियोग्य किल विष्कास चैकसः त्रयस्त्रिंश लोकपाल वर्जिया व्यंतर ज्योतिष्का पूर्व्यो द्विंद्रा काय प्रविचारा आ ऐसा नाथ शेषः स्पर्श रूप शब्द मन प्रविचारा परे परिविचारा भवन वासिनो सुर नाग विद्युत सुपर्णाग्नि वातस्तनितो दधिद्वीप दिक् कुमारा व्यंतरा किन्नर किम पुरुष महोरक गंधर्व यक्ष राक्षस भूत पिशाचा ज्योतिष्का सूर्या चंद्रमसो ग्रह नक्षत्र प्रकीर्णक तारकाश्च मेरु प्रदक्षिणा नित्य गतियो निर्लोके तत्कृतः काल विभागः बहिर्वस्थिता वैमानिस्का कल्पोपपन्नः कल्पातीताश्च उपर्युपरि सौधर्मेशान सानत कुमार माहेंद्र ब्रह्म ब्रह्मोत्तर लांतव कापिष्ट शुक्र महाशुक्र सतार सहस्रारेश्वानत प्राणतयोरारणाचित्यो नर्वसु ग्रेवेयिकेषु विजय वैजयंत जयंता परिजातेषु सर्वार्थ सिद्धौ च स्थिति प्रभाव सुख धुतिलेस्या विशुद्धिन्द्रियावधि विषय तोधिका गति शरीर परिग्रहाभि मानतो हीना पीत पद्म शुक्ल लेस्या द्वि त्रिशेषेषु प्राग ग्रेवैकेभ्य कल्पाः ब्रह्म लोकालया लौकांतिका। सारस्वतादित्य वहन्यरूण गर्दतोय तुषिताव्या वाधारिष्टाश्च विजयादिषु द्विचर्मा औपपादिक मनुष्येभ्य शेषास्त्रियज्ञो नयः स्थिति रसुर नाग सुपर्ण द्वीप शेषाणाम सागरोपम त्रिल्योपम मार्धहीन मिता सौधर्मे शानयो सागरोप में अधिके सानत कुमार माहेन्द्रयो सप्त त्रिसप्त नवेकादश त्रयोदश पंचदश भी रधिकानितु आर्णाच्युता दूर्ध्वमय के केन नवसु ग्रेवेकेषु विजयादिषु सर्वार्थ सिद्धौ च अपरापल्योपम मधिकम परतः परतः पूर्वा पूर्वानंतरा नारकाणां च द्वितीयादिषु 10 वर्ष सहस्राणि प्रथमायां भवनेषु च व्यंत्राणां च परापल्योपम मधिकम ज्योतिष्काणां च तदष्टभागोपरा लोकान्तिकानां मष्टो सागरोपमाणि सर्वेषाम् इति तत्वार्थ सूत्रे मोक्षशास्त्रे चतुर्थोध्याय। नमो नमः। बहुत अच्छा पाठ किया। उदक चंदन तंदुल पुष्प कई चर सुदीप सुधूप फलार्घ कई धवल। धर्माकाश पुद्गला द्रव्याणि जीवास्य नित्यावस्थितान्य रूपाणि रूपिणः पुद्गलः आ आकाशादेक द्रव्याणि निष्क्रियाणि च असंख्या प्रदेशा धर्माधर्मेक जीवानाम् आकाशस्यानन्ता संख्येय संख्येयाश पुद्गलानां नाळो लोकाकाशे अवगः धर्माधर्मयो कृष्णे एक प्रदेशादिषु भाज्या पुद्गलानाम् असंख्या भागादिषु जीवानां प्रदेश संहार विसर्पभ्यां प्रतिपद गतिस्थित्युपग्रहो धर्माधर्मयो रूपकारः आकाशस्य वगः शरीर वाग्मनः प्राणापाना पुद्गलानां सुख दुःख जीवित मरणोपग्रहस्य परस्परोपग्रहो जीवानां वर्तना परिणाम क्रियः परत्वा परत्वे च कालस्य स्पर्श रस गंध वर्णवन्तः पुद्गलः शब्द बंध सूक्ष्म स्थौल्य संस्थान भेद तमस्य छाया तपोद्भवन्तस्य अण्वः स्कंधाश्च भेद संघातेव उत्पद्यन्ते भेदा दणु भेद संघाताभ्या चाक्षुषा सत् द्रव लक्षणम् उत्पाद व्यय द्रव्य युक्तं सत् तद् भावा वयं नित्यम् अर्पिता नर्पित सिद्धे स्निग्ध वृक्षत्वात् बंधा न जघन्य गुणानां गुण साम्ये सदृशानां द्वैधिकादि गुणानां तु बंधैधिको पारिणामिको च गुणपर्यवद् द्रव्यं कालस्य सोऽनन्तः समया द्रव्याश्रया निर्गुणा गुणः तद्भाव परिणामः इति मोक्षशास्त्रे तत्त्वासूत्र पंचमो अध्याय। नमो नमः। बहुत अच्छा। उदक चंदन तंदुल पुष्प कई चर सुदीप सुधूप फलार्घ कई धवल मंगल गान रवा कुल जिन ग्रहे जिन सूत्र महाम यजे ओम। काय वांग मनः कर्म योगः सह आस्रवः शुभ पुण्यस्य शुभ पापस्य स कसाया कसायो सांप्रायिकेर्या पथयो इंद्रिय कसाया वतत्क्रिया पंचचतुः पंच पंचविंशति संख्या पूर्वस्य भेदा तीव्र मंद ज्ञाता ज्ञात भावाधिकरण वीर्य विशेषभ्यस्य तद विशेषः अधिकरणम जीवा जीवा आद्यम संरंभ समारंभारंभ योग कृत कारितानुमत कसाय विशेषच त्रिस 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 चतुश्चैकसः निर्वर्तना निक्षेप संयोग निसर्गा द्वि चतुर्द्वि त्रि भेदाः परम तत्प्रदोष निहनव मात सर्यांतराया साधनोपघाता ज्ञान दर्शनावर्ण्यो दुख शोक तापा क्रंदन वध परिदेव नान्यात्म परोभय स्थानन्य सद्वेदस्य भूत भत्न्यु कंपादान सराक्षयामि योगः क्षांतीय शौच मिति सद्वेदस्य केवली श्रुत संघ धर्म देवावर्णवादो दर्शन मोहस्य कसायो दयात्रिप परिणामस्य चारित्र मोहस्य वैवारंभ परिग्रहत्वं नारकास्यायुषः मायातेर यज्ञनस्य अल्पारंभ परिग्रहत्वं मानुषस्य स्वभाव मार्दवं च नियशील प्रतत्तं च सर्वेषां सराग संयम संयमा संयम काम निर्जरा बाल तपांसी दैवस्य सम्यक्त्वं च। योगवक्रता विसंवादनं च शुभस्य नाम्नः तद्विपरीतं शुभस्य दर्शन विशुद्धिर विनय संपन्नता शीलव्रते सौनतिचारो वृक्ष ज्ञानोपयोग संवेगो शक्तितस त्याग तपसी साधु समाधि वैयावृत्तकरण महृदाचार बहुश्रुत प्रवचन भक्ति रावसका परिहाणि मार्ग प्रभावना प्रवचन वत्सलत्व मिति तीर्थकरत्वस्य परमात्मनिंदा प्रशंसे स दतस गुणोच्छादनोद भावने च निचेर गोत्रस्य तद विपर्यो नीचैवृत नुतसेको चोतरस्य विघ्नकरण मंत्रायस्य इति तत्वार्थसूत्रे मोक्षशास्त्रे षष्ठो अध्याय। नमो नमः। हिंसा नितस्य ते अब्रह्म परिग्रहेभ्यो विरतिर्व्रतम देश सर्वतोणुमहति तत्स्थैर्यार्थं भावनाः पंच पंच वांग मनो गुप्तीर्या दान निक्षेपण समित्या लोकित पान भोजनानि पंच क्रोध लोभ भीरुत्व हास्य प्रत्याख्यानान्यनुवीचि भाषणं च पंच शून्यागार विमोचितावास परोपरोधाकरण भैक्ष शुद्धि सधर्मा विसंवादः पंच स्त्री राग कथा श्रवण तन मनोहरांग निरीक्षण पूर्वव्रतानुस्मरण वृषयेष्ट रस स्वशरीर संस्कार त्यागः पंच मनोज्ञा मनोज्ञेन्द्रिय विषय राग द्वेष वर्जनानि पंच हिंसादेश विहामुत्रा पाया वद्य दर्शनम दुःखमेव वा मैत्री प्रमोद कारुण्य माध्यस्य ध्यानि च सत्व गुणाधिक क्लिश्यमाना विनयेषु जगत काय स्वभावौ वा संवेग वैराग्यार्थम प्रमत्त योगात् प्राण व्यपरोपणम हिंसा असदविधान मनितम अदत्ता दानं स्तेयं मैथुन ब्रह्म मूर्छा परिग्रह निशल्यो व्रति अगारयन्गारश्च अणुव्रतो गारी दिग्देशानर्थदंड विरति सामायिक प्रोषधोपवासोपभोग परिभोग परिमाणातिथि संविभाग व्रत संपन्नश्च मारणान्तिकीं सल्लेखनां जोषिता शङ्काकाङ्क्षा विचिकित्सान्य दृष्टप्रशंसा संस्तवः सम्यक् दृष्टेरतिचारः व्रतशीलेषु पञ्च पञ्च यथाक्रमं बन्धवधच्छेदाति भारारोपणान् पान्निरोधः मिथ्योपदेश रहोभ्याख्यान कूटलेखक क्रिया न्यासापहार साकार मंत्र भेदा स्तेन प्रयोग तद हितादान विरुद्ध राज्यातिक्रम हीनादिक मानोन्मान प्रतिरूपक व्यवहारा पर विवाह करणे त्वरिका परिग्रहिता परिग्रहिता गमनानंग क्रीड़ा काम तीव्राभिनिवेशः क्षेत्र वास्तु हिरण्य सुवर्ण धन धान्य दासी दास कुप्य भाण्ड प्रमाणातिक्रमः ऊर्ध्वाधस तिर्यग व्यतिक्रम क्षेत्र वृद्धि स्मृत्यंतराधानानि आनयन प्रेषक प्रयोग शब्द रूपानुपात पुद्गलक्षेपा कंदर्प कौत कुच्च मौखर्य समीक्ष्यादि करणोपभोग परिभोगानर्थक्यानि योग दुप्रणिधानानादर स्मृत्यनुपस्थानानि अप्रत्यवेक्षिता प्रमार्जितोत सर्गादान संस्तरोपक्रमणानादर स्मृत्यनुपस्थानानि सचित्त संबंध सम्मिश्राभिषव दुक्पक्वाहारा सचित्त निक्षेपापिधान परव्यपदेश मात्सर्य कालातिक्रमा जीवित मरणाशंसा मित्रानुराग सुखानुबंध निदानानि अनुग्रहार्थं स्वस्याति सर्गोदानं विधि द्रव्य दातृपात विशेषात् तद्विशेषः इति तत्वार सूत्रे सप्तमो अध्याय। नमो नमः। मिथ्या दर्शना विरति प्रमाद कसाय योगा वंद हेतवः सकसायत्वा जीवा कर्मणो योग्यान पुद्गला न दत्तेषा वंदः प्रकृति स्थित्यानुभव प्रदेशात् तद्विदयः आद्यो ज्ञान दर्शनावरण वेदिनी मोहिनी गोतांतरायः 5 9 2 28 20 24 2 5 भेदा यथाक्रमं मतिश्रुतावधि मनःपर्याय केवलानां चक्षुरचक्षु रवधि केवलानां निद्रा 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 प्रचला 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 स्त्यान हृदयश्च सा दशद्वेध्ये दर्शन चारित्य मोहिनीया कषाय कषाय वेदिनी आख्याश 3 2 9 16 भेदा। सम्यक्त मिथ्या तदुभयान्य कसाय कसाय हास रति रति शोक भय जुगुप्सा स्त्री पुन नपुंसक वेदा अनंतानुबंध प्रत्याख्यान प्रत्याख्यान संजुलन विकल्पास चैकसः क्रोध मान माया लोभा नारक तरिज्ञोन मानुष देवानि गति जाति शरीरांगोपांग निर्माण बंधन संघात संस्थान सहनन स्पर्श रस गंध वर्णानुपूर्व गुरु लघुपघात परघाता तपोच्छोदो धोतोच्छ्वास विहायो गत्या प्रत्येक शरीर सुभग सुस्वर शुभ सूक्ष्म पर्याप्ति स्त्रादेह यशः कीर्ति क्षेत्राणि तीर्थ करत्तम च उच्चैर्नीचैश्च दान लाभ भोगोपभोग वीर्याणाम आदि तृष्णा मंत्रायश्च 34 सागरोपम कोटि कोट्याः परास्थितिः सप्ततिर्मोहिनीयस्य विंशतिर्नाम गोत्योः 33 सागरोपमान्यायुषः अपरा 12 मुहूर्ता वेदनीयश्च नाम गोत्योरष्टौ शेषाणां मंतर्महूता विपाकोऽनुभवा सा यथानां ततस्य निर्जरा नाम प्रत्याह सर्वतो योग विशेषात् सूक्ष्मैक क्षेत्रावगाह स्थिता सर्वात्म प्रदेशे शवनंतानंत प्रदेशः सद्वेद स्वायुर्नाम गोत्राणि पुण्यम अतोत्यन्यत् पुण्य अतोन्यत् पापम इति तत्त्वार्थ अष्टमो अध्याय। नमो नमः। वो सबने अच्छा पाठ करा, बहुत अच्छा किया। आश्रव निरोध संवर सगुप्ति समिति धर्मानुप्रेक्षा परिषय चारित्रैः तपसा निर्जरा च सम्यग योग निग्रहो गुप्ति ईर्या भाषे षडादान निक्षेपो सर्ग समित्य उत्तम क्षमा माधव आर्जव शौच सत्य संयम तपस्त्यागा किंचन ब्रह्मचर्याणि धर्म अनित्या शरण संसारेकत्वानत्वा शुच्याश्रव संवर निर्जरा लोक बोधि दुर्लभ धर्म स्वाख्या तत्वानुचिंतन मनुप्रेक्षा मार्गाच्यन निर्जरार्थम परिषोडव्य परिशः क्षुत्पिपाशा शीतोष्णदंशमशक नाग्न्या रति स्त्री चर्या निषद्या शय्या क्रोश वध याचना लाभ रोग तृणस्पर्श मल सत्कार पुरस्कार प्रज्ञा ज्ञानी दर्शनानि सूक्ष्म सांपरायश छद्मस्त वीतरागयोश 14 एकादश जिने बादर संप्राये सर्वे ज्ञानावर्णे प्रज्ञा ज्ञाने दर्शन मोहंतराय यो रदर्शन लाभो चारित्र मोहे नाग्न्या रति स्त्री निषद्या क्रोश याचना सत्कार पुरस्कारः वेदनीये शेषाः एकादयो भाज्या युपद देकस्मिन्नैकोन विंशतेः सामायिक छेदोपस्थापना परिहार विशुद्धि सूक्ष्म सांप्राय यथाख्यात मिति चारित्रम अंशनाव मौदर्य व्रति परिसंख्यान रस परित्याग विविध शय्यासन काय क्लेशा बाह्यम तप प्रायश्चित विनयवृत्ति स्वाध्याय वित्सर्ग ध्यानान्युत्तरम 9 14 पंच द्विभेदा यथाक्रमं प्राग् ध्यानात् आलोचना प्रतिक्रमण तदुभय विवेक व्युत्सर्ग तपश्चेत परिहारोपस्थापना ज्ञान दर्शन चारित्रोपचाराः आचार्योपाध्याय तपस्वी शैक्ष ज्ञान गढ़ कुल संघ साधु मनोज्ञानाम वाचना प्रश्नानुप्रेक्षाम्नाय धर्मोपदेशा बाह्याभ्यंतरोपद्योः उत्तम सहनन एकाग्र चिंता निरोधो ध्यान मांतर मुहूर्तात् आर्त रौद्र धर्म शुक्लानि परे मोक्ष हेतु आर्त ममनोज्ञ संप्रयोगे तद विप्रयोगाय स्मृति समन्वहारः विपरीतं मनोज्ञस वेदनायाश्च निदानं च तद्विरश देत्विरत प्रमत्त संयतानां हिंतानतस्ते विषय संरक्षणेभ्यो रौद मविरत देशविरतयोः आज्ञापाय विपाक संस्थान विचयाय धर्म्यम शुक्ले चाद्ये पूर्वविद परे केवलिन प्रत्याकत्वैकत्व वितर्क सूक्ष्म क्रिया प्रतिपाति व्युपरत क्रिया निवर्तिनी त्रैक योग काय योगा योगानाम एकाश्रय सवितर्क विचारे पूर्वे अविचारम द्वितीयम वितर्क श्रुतम विचारोर्थ व्यंजन योग संक्रांति सम्यक दृष्टि श्रावक विरतानंत वियोजक दर्शन मोह छपकोप शमकोप शांत मोह छपक क्षीण मोह जिना क्रमशो संख्ये गुण निर्जराह पुलाक वकुश कुशील निर्ग्रंथ स्नातक निर्ग्रंथाः। संयम श्रुत प्रतिसेवना तीर्थलिंग लेश्योपादस्थान विकल्पतः साध्या इति तत्वार्थ सूत्रे मोक्ष अध्याय नवम अध्याय नमो नमः। मोह छया ज्ञान दर्शनावरणांतराय छया च केवलम बंध हेत भाव निर्जराभ्याम कृत्स्न कर्म विप्र मोक्षो मोक्षः औपसामिकादि भव्यत्वानां च अन्यत्र केवल सम्यक्त्व ज्ञान दर्शन सिद्धतेभ्यः तदनंतर मूर्ध्वं गच्छत्यालोकांत पूर्वप्रयोगा दसंगत्वात् बंधच्छेदात् तथा गति परिणामात् च आबिद कुलाल चक्रवद व्यपगत लेपालाम्बु बदेरंड बीज बदग्नि शिखावच्च धर्मास्तिकाया भावात् क्षेत्र काल गति लिंग तीर्थ चारित्र प्रत्येक बुद्ध बोधित ज्ञानावगाहनांतर संख्याल बहुत्वतः साध्यः इति तत्त्वात् सूत्रे मोक्षशास्त्रे दशमोऽध्याये। उदक चंदन तंदुल पुष्प कैचर सुदीप सुदू।